तेनाक्षरसमाम्नायनिधिर्नमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं भाष्यकारं पतञ्जलिं श्रोत्राहन्ति च वन्दे महर्षिभिरहद्यं यत्पुण्यमनुष्यकरोति अस्माकम् अन्तिमः वर्गः आसीत्। तत्र परह्यः वयं तत्र यज जप दशां यङः इति सूत्रपर्यन्तम् अध्ययनं कृतवन्तः। तत्र ऊक प्रत्ययविधायकं सूत्रमासीत्। यङन्तेभ्यः यज जप दश एतेभ्यः धातुभ्यः ऊक इति प्रत्ययः भवति इति आसीत्। तत्र यायजूकः जञ्जपूकः दन्तशूकः इति रूपत्रयम् अस्माभिः दृष्टं। तत्समाप्य वयम् इदानीम् अग्रे गच्छामः। तत्र अग्रिमं सूत्रमस्ति। तत्र नामि कम्बि स्म्य स्मि तत्र किं किमस्ति? नाम कम्प स्मि अनन्तरम् अज नञ्पूर्वक जस् अजस् कम हिंस दीपो रः इति अस्ति सूत्रम्। तत्र पश्यामः। अत्र एतत् सूत्रमस्ति। तत्र सूत्रं पश्यामः। नमि कम्बिस्मि अजस कम हिंस दीपः रः इति पदद्वयं तत्र अस्ति। पदद्वयं द्विपदं सूत्रं र प्रत्यय विधायकं सूत्रं। नमि कम्बिस्म्यजस कम हिंस दीपो रः नमि कम्बिस्म्यजस कम हिंस दीपो रः र प्रत्यय विधायकं सूत्रं। केभ्यः धातुभ्यः? नम कम्प स्मि नञ्पूर्वक जस् कम हिंस अनन्तरं दीप एतेभ्यः धातुभ्यः नाम कम्प स्मि नञ्पूर्वक जस् कम हिंस अनन्तरं दीप धातु एतेभ्यः धातुभ्यः र प्रत्ययः भवति। तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु इति अस्ति। तर्हि एतावन्तः धातवः सन्ति। एतेभ्यः कस्मिन् अर्थे? तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु किं भवति? र प्रत्ययः भवति। नमि कम्भि स्मि अजस कम हिंस दीप इति धातवः कृत् इति अनुवर्तते। अन्य सर्वं यथा पूर्वं तत्र अधिकारः प्रत्ययः प्रश्चयति। नम्यादिभ्यः धातुभ्यः तच्छीलादिषु कर्तृषु र प्रत्ययः भवति इति अस्ति। तत्र नम्यादिभ्यः धातुभ्यः तच्छीलादिषु अर्थेषु तत्र र प्रत्ययः भवति इति तस्य आशयः। यदा नम्रः इत्यादि उदाहरणानि भवन्ति। नम्रं काष्ठं तत्र पश्यतु। कम्प्रा शाखा स्मेरं मुखम् अजस्रं जुहोति हिंस्रं रक्षः। पुनः दीप्रं काष्ठम् अजस्रम् इति जसुमो तत्र भिन्न विवरणमस्ति अग्रे। तर्हि एवं तत्र विवरणमस्ति। तत्रापि सिद्धान्तकौमुद्यामपि उदाहरणानि दत्तानि सन्ति। नम्रः कम्प्रः स्मेरः। कम्प्रः इति तु पूर्वम् अस्माभिः दृष्टं। यदा एक अपवादविषयः तत्र आगतः तदा एतस्य सूत्रस्य उल्लेखः अस्माभिः कृतः अस्ति। द्वित्रिसूत्रेभ्यः पूर्वम् अयं विषयः आगतः अस्ति। तदा एतत् सूत्रं वयं तत्र कम्प्रा इत्यादि उदाहरणानि वयं तत्रापि दृष्टवन्तः। कम्प्रा शाखा इत्यादिकम्। अस्तु।
तर्हि एवमस्ति एवं स्थिते सति तर्हि अग्रे वयं गच्छामः एतस्य उदाहरणानि वयं पश्यामः सूत्रविवरणं तावदेव अस्ति नमिकं विस्म्यजस कम हिंसा दीपो रः इति तत्र अस्ति एकैकम् उदाहरणं पश्यामः प्रथमम् उदाहरणमस्ति नम्रः इति उदाहरणमस्ति नम्रः इति कः धातुः भवति कः धातुः नमि नम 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 धातु अस्ति खलु नमु नमु इति धातु भवति नमु न इति आवश्यकं भवति एकक्षणं मुद्रणे न मु इति अस्ति इदानीं किमर्थं नायाति नकारः स्थाप्यते चेत् दन्त्यः स्थाप्यते चेत् नम नम इत्येव स्थापयामि एवं करोति चेत् आयाति पश्य नम इति ओरिजिनल् धातु वयं स्थापयामः न तथा न दृश्यते अस्तु मूलतः धातु अस्ति नम इति अस्ति नम प्रह्वत्ते शब्देश इति नमति यदा टु सल्यूट टु ग्रीट टु रेस्पेक्ट इत्यादिषु अर्थेषु तर्हि तत्र नमति नमतः नमन्ति नमसि नमतः नमथ नमामि नमावः नमामः इति सिद्धरूपमस्ति वयं जानीमः एतत् सिद्धरूपं पूर्वमेव तर्हि नम इति अस्ति नम धातु प्रह्वत्वे शब्दे इति अस्ति धातोः अर्थः तर्हि तत्र नम धातोः किं भवति प्रक्रिया कथं भवति न नम इति भवति नम अनन्तरं किं भवति र प्रत्ययः भवति तर्हि मिलित्वा नम्र इति भवति तत्र विशेषतया किमपि न करणीयमस्ति नम्र इति भवति तस्मात् सुप्रत्ययः भवति पश्यतु नम्रः इति सिद्धरूपं तत्र नम्रः इति भवति तदनन्तरम् अग्रिमम् उदाहरणं किमस्ति द्वितीय अपरधातुः कः अस्ति कम्प धातुः अस्ति न कपि चलने इति धातु कः धातुः कपि चलने कपि चलने इति धातु आत्मनेपदी तत्र कंपते कंपेते कंपन्ते कंपसे कंपेथे कंपन्त्वे कंपे कंपावहे कंपामहे इति कपि चलने इति तत्र इतितो नुम् धातोः इति सूत्रेण नुमागमः भवति तस्य पुनः अनुस्वारस्य तत्र अनुस्वारः परसवर्णः इत्यादिकं भूत्वा कंप इति भवति तर्हि कंप तत्र मूलतः धातु किमस्ति कप् इति अस्ति खलु कप् इति अस्ति तर्हि तत्र इदित् अस्ति इति कृत्वा किं भवति नुम् इति तु नुम् धातुः नुमागमः भवति नुमागमः भवति चेत् कम्प इति भवति न कम्प इति भवति तस्य पुनः नकारस्य अनुस्वारस्य परसवर्णः तर्हि किं भवति कम्प इति भवति तस्मात् अनेन सूत्रेण र प्रत्ययः तर्हि मिलित्वा किं भवति प्र इति भवति तस्मात् सुप्रत्ययः सुप्रत्यये रुत्ते विसर्गे कम्प्रः इति रूपं भवति कम्प्रः कम्प्रः इति रूपं नेक्स्ट् अस्ति स्मेरः
कम्प्रः इत्युक्ते यस्य कम्पनस्वभावः अस्ति सः कम्प्रः। कम्पनस्वभावी इत्यर्थः। कम्प्रा शाखा इत्यादि भवति खलु। यथा नम्रः इति यस्य नतत्वं नतमस्तकत्वं चुक्ना यस्य स्वभावः अस्ति सः अस्ति नम्रः। स्मेरः यः यदा मन्दहासादिकं करोति हसति तादृशः अस्ति स्मेरः इति, तादृशस्वभाववान् इत्यर्थः स्मेरः इत्युच्यते। तत्र कः धातुः अस्ति? तत्र धातुः अस्ति स्मिङ् इति धातुः अस्ति। स्मिङ् धातुः अस्ति। ईषद्हसनमस्ति। पूर्णरूपेण अट्टहासः नास्ति, रावणवद् हासः न। यदा किञ्चित् ईषत् मात्रम् ईषद्हसने तर्हि तत्र श्मिङ् इति धातुः अस्ति। ईषद्हसने स्मयते स्मयेते स्मयन्ते स्मयसे स्मयेथे स्मयद्वे स्मये स्मयावहे स्मयामहे इति सिद्धरूपं भवति। तर्हि तत्र श्मिङ् अस्ति, धात्वादेः शः तत्र सकारः भवति, तत्र पुनः स्मि इति प्रयोगः भवति। स्मि इति भवति। स्मि इति तत्र प्रयोगदशायां स्मि इति धातोः तत्र रप् प्रत्ययः भवति। स्मि इति धातोः रप् प्रत्ययः भवति चेत् स्मि र, तर्हि सार्वधातुक अर्धधातुकयोः इति सूत्रेण तत्र गुणः भवति। स्मे इति भवति, र इति भवति, मिलित्वा स्मेर इति भवति। स्मेर, तस्मात् सुप्रत्ययरुत्वे विसर्गे स्मेरः इति प्रयोगः भवति। स्मेरः। तत्र अपरधातुः अस्ति जसि। जसिः नञ्पूर्वः क्रियासातित्ये वर्तते इति अस्ति। तत्र अजस्रम् इति अस्ति। अजस्रम् इति शब्दः वस्तुतः क्रियायाः आवृत्ति भवति, तस्मिन् अर्थे प्रयुज्यते। अजस्रम् इत्युक्ते तस्य अर्थः कः? तत्र क्रियासातत्यं दर्शयति। बहुवारम् इत्यर्थे अजस्रम् इति प्रयोगः भवति। तर्हि वस्तुतः जसु मोक्षणे इति धातुः अस्ति, तर्हि अर्थः भेदः भवति, महान् भेदः भवति। मूलतः जसु धातुः अस्ति, तस्य कः अर्थः? जसु मोक्षणे इति दिवादि धातुः अस्ति। पश्यतु, तत्र जस्यति, टु लीव्, टु सेट् फ्री इत्यादिषु अर्थेषु जस्यति, जस्यतः, जस्यन्ति, जस्यसि, जस्यथः, जस्यथ, जस्यामि, जस्यावः, जस्यामः इति सिद्धरूपमस्ति। तथा अस्ति। तर्हि अत्र एवमस्ति, तत्र नञ्य उपसर्गः भवति। तत्र जसि नञ्यपूर्वः जसिः, अर्थात् नञ्य इति उपसर्गपूर्वक जस धातोः क्रियासातित्ये वर्तते। नञ्यपूर्वः जसिः क्रियासातित्ये वर्तते। अर्थात् किमस्ति? अजस्रम् इत्युक्ते सन्ततम् इत्यर्थः, निरन्तरं सन्ततम् इत्यर्थः, क्रियासातत्यं दर्शयति। यदा तत्र निरन्तरतां दर्शयति इत्यर्थः, क्रियायाः निरन्तरतां दर्शयति इति। तत्र अजस्रम् इति तत्र प्रयोगः अस्ति। तत्र दत्तमस्ति, पश्यतु। अजस्रं जुहोति इति उदाहरणं पश्यतु। अजस्रं जुहोति इत्युक्ते निरन्तरं यज्ञं करोति इत्यर्थः। यज्ञस्य नैरन्तर्यं दर्शयति। अजस्रं जुहोति, बहुवारं करोति, निरन्तरतां दर्शयति इति अजस्रम् इति। तदेव विशेषनियमः। अर्थात् नञ्यपूर्वक जस धातोः अर्थः नैरन्तर्यं, तस्य अर्थः तदेव तत्र क्रियासातत्यं, क्रियासातत्ये अर्थे इत्यर्थः। क्रियासातत्यं नाम क्रियायाः नैरन्तर्यम् इत्यर्थः। तर्हि अत्र कथं भवति इति पश्यामः।
आ इति नञ् अस्ति अनन्तरं जस् जस् इति अस्ति आजस् इति अस्ति जस् इति तस्मात् पुनः रप्रत्ययः मिलित्वा अजस्र इति भवति अजस्र इति भवति तस्मात् सुप्रत्यय आदेशे पूर्वरूपे अजस्रम् इति नपुंसकलिङ्गं रूपम् अजस्रम् इति रूपं भवति सुप्रत्ययस्य अमादेशः भवति पूर्वरूपं भवति क्षम्यताम् एकनिमेषः मम अत्र विद्युत् गता पश्यामः इदानीं किम् अजस्रम् इति उक्तं तदनन्तरम् अग्रिमम् उदाहरणं किमस्ति नम्रः अभवत् तदनन्तरं कम्प्रः अभवत् नम्रः कम्प्रः स्मेरः जसि नञ्पूर्वः क्रियासादित्ये वर्तते अजस्रं सन्ततम् इत्यर्थः कम्रः इति अस्ति कम्रः कमुकान्तौ कम्रः इति कमुकान्तौ इति धातु तद् वयम् इतः पूर्वं दृष्टवन्तः तेन कारणेन तत्र पुनः द्रष्टव्यं नास्ति एकक्षणम् एतत् कंप्यूटर् कीबोर्ड मध्ये एक लाइट अस्ति खलु तत् कुतः उद्घाटयति विस्मृतवान् कम धातु कम कम धातोः अपि एवमेवं रप्रत्ययः भवति कम्र इति भवति रूपं कम्र इति भवति तस्मात् कम्र इत्यस्मात् सुप्रत्ययऋत्वे विसर्गे कम्रः इति रूपं नेक्स्ट अग्रिमधातु कः अस्ति हिंस हिंसायाम् एवं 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 हिंस हिंस धातु हिंसि हिंसायाम् इति अस्ति हिंसि हिंसायाम् इति धातु अस्ति हिंसि धातु हिंसायां तर्हि कथं भवति तदितः पूर्वं दृष्टमस्ति अस्माभिः तेन कारणेन इदानीं हिंस इति अस्ति धातु हिंस धातु तस्मात् रप्रत्ययः मिलित्वा हिंस्र इति भवति हिंस्र इति भवति सुप्रत्ययऋत्वे विसर्गे हिंस्रः इति तत्र अस्मिन् प्रकरणे इतोपि एकमस्ति दीपधातु दीपी दीप्तौ इति धातु अस्ति दीपी दीप्तौ दिवादिगणे धातु अस्ति दीप्यते दीप्यते दीप्यन्ते इति धातु दीपी दीप्तौ इति धातुः अस्ति तस्मात् रप्रत्ययः भवति चेत् किं भवति दीप र दीप्रः इति यस्य प्रकाशनं यस्य स्वभावः अस्ति सः प्रकाशनं यस्य स्वभावः अस्ति सः इत्यर्थः दीप्रः
किं भवति दीप इति धातु तस्मात् रप्रत्ययः एवं दीप्र इति भवति दीप्र इति भवति तस्मात् सुप्रत्ययरुत्वे विसर्गे दीप्रः इति भवति दीप्रः इति भवति राइट इति तत्र सिद्धरूपं भवति राइट अग्रे अग्रे गच्छामः तर्हि तत्सूत्रं विवरणं समाप्तं हिंस्रः दीप्रः इति तदा वयम् अग्रे गच्छामः सनाशंस भिक्ष उः इति अग्रिमं सूत्रं सनाशंस भिक्ष उः इति अग्रिमं सूत्रं प्रत्ययः स्पष्टः उः इति दृश्यते उप्रत्यय विधायकं सूत्रम् उप्रत्यय विधायकं सूत्रं केभ्यः धातुभ्यः तत्र सन्नन्त धातुभ्यः तदनन्तरं पुनः आ उपसर्गपूर्वक शंस धातु भिक्ष धातु एवं त्रयम् तर्हि एकवारं पश्यामः धातु एतत् पश्यामः किमस्ति सूत्रसङ्ख्या का अस्ति 3148 3131 एतदस्ति खलु तत्र पश्यतु सन आशंस भिक्ष इति अस्ति पञ्चमी एकवचनं तत्र सञ्च आशंसश्च भिक्ष च तेषां समाहारद्वन्द्वः सनाशंस भिक्ष तस्मात् सनाशंस भिक्षः इति उप्रत्ययः विधीयते सनिधि सन् प्रत्ययान्तः शब्दाः गृह्यन्ते न तु सनिः धातुः अत्र सन् इति धातुः नास्ति तद्विशेषतया ज्ञातव्यम् अत्र सूत्रे सन् इति दृश्यते सन् इति धातुः नास्ति सन् इति अत्र किमस्ति तत्र सन्नन्त प्रत्यय सन् प्रत्ययान्त शब्दाः गृह्यन्ते सन्नन्तेभ्यः धातुभ्यः आशंसेर्भिक्षेश्च इत्युक्ते आ उपसर्गपूर्वक शंस धातु भिक्ष धातु एतेभ्यः तच्छीलादिषु अर्थेषु कर्तृषु किं भवति तत्र उप्रत्ययः भवति इत्यर्थः तर्हि सन्नन्तेभ्यः धातुभ्यः आ उपसर्गपूर्वक शंस धातोः भिक्ष धातोः च किं भवति तच्छीलादिषु अर्थेषु कर्तृषु उप्रत्ययः भवति चिकीर्षुः इति उदाहरणं यदा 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 कर्तुम् इच्छा अस्ति सः तादृश स्वभाववान् किं भवति चिकीर्षु इत्युच्यते यदा डुकृञ्जकरणे इति कृधातोः रूपमस्ति तत्र कथं भवति सन्नन्तप्रक्रिया इतः पूर्वम् अस्माभिः कृतमस्ति सन्नन्तप्रक्रिया कृतमस्ति इति कृत्वा पुनः करणीयं वा तत् न आवश्यकता नास्ति कारणं तत्र अहं साक्षात् चिकीर्ष शब्दादेव अग्रे गच्छामि कारणं बहुवारं चिकीर्ष शब्दः एव अस्माभिः कृतः पूर्वं तेन महान् समयः गच्छति एतस्य पृष्ठतः भवन्तः पूर्वतनवर्गान् एकवारं स्मरतु तत्र कृ धातोः धनाद्यन्तो तत्र कृ धातोः सन् प्रत्ययः भवति चेत् तत्र पुनः किं भवति संज्ञानोः इति एतत् सर्वं भवति द्वित्वं भवति अलादिशेषः एतत् सर्वं भूत्वा किं भवति चिकीर्ष इति सन्नन्तरूपपर्यन्तं भवति चिकीर्ष कथमस्ति चिकीर्ष इति सन्नन्तशब्दः सनाद्यन्ता धातवः इति सूत्रेण
सनाद्यन्ता धातवः इति सूत्रेण एतस्य धातुसंज्ञा भवति। धातुसंज्ञा भवति इति कृत्वा अनेन सूत्रेण सनाद्यन्त तत्र न सनाशंसभिक्ष उ इति सूत्रेण अत्र उ प्रत्ययः भवति। एवमस्ति। चिकीर्ष उ, चिकीर्ष इति सन्नन्तशब्दः। तर्हि तत्र उ इति भवति, सनाशंसभिक्षु उ इति। तत्र किं भवति पुनः अग्रे? तत्र उकारस्य अर्धधातुकं शेषः, अर्धधातुकसंज्ञा, अर्धधातुकसंज्ञा भवति चेत् अतो लोपः इति सूत्रेण तत्र किं भवति? षकार उत्तरवर्ती अकारस्य लोपः भवति। अतो लोपः इति तत्र लोपः भवति। कस्य लोपः भवति? चिकीर्ष इत्यत्र षकार उत्तर अकारस्य लोपः भवति। अकारस्य लोपः भवति चेत् चिकीर्ष चिकीर्ष इति भवति। किं भवति? चिकीर्ष इति भवति। तस्मात् उ भवति। मिलित्वा किं भवति? मिलित्वा चिकीर्षु इति भवति। चिकीर्षु, चिकीर्षु इति भवति। तस्मात् सुप्रत्यये अनन्तरं ऋत्वे अनन्तरं विसर्गे किं भवति? चिकीर्षुः, चिकीर्षुः इति सिद्धरूपं भवति। एवमस्ति। तदनन्तरं पुनः अग्रिमम् उदाहरणमस्ति। आ उपसर्गपूर्वक शंसधातु आशंसुः इति उदाहरणम्। आशंसुः आङः शसि इच्छायाम् इति आङ्पूर्वक शसुधातोः अर्थः किमस्ति? इच्छा। आङः शसि इच्छायाम् इति अस्ति। आङः शसि, शसधातु है ना? शासु अनुशिष्टौ इच्छाया शंस इच्छाया एतदस्ति। आम्, शसि इच्छायाम् इति धातुः अस्ति। अयं धातुः प्रायः आङ् उपसर्गपूर्वकः एव प्रयुज्यते। अतः अत्र तादृशानि एव रूपाणि दर्शितानि भवन्ति इति अत्र। आङ् उपसर्गपूर्वक शस् धातु शंस इति अस्ति। तर्हि आ पश्यतु, शंस शस इच्छायाम् इति अस्ति। शस इच्छायाम् आशंसते। आ अनन्तरं किमस्ति? शंस इति अस्ति खलु? आ शंस इति अस्ति। तस्मात् उप्रत्ययः आ उपसर्गपूर्वक शंस धातु शत्सनाशंस भिक्ष उ इति सूत्रेण तत्र उप्रत्ययः। उप्रत्यय यदा यदा किं वदामः? इच्छा यस्य स्वभावः अस्ति, स्वभावतः यस्य इच्छा इच्छा स्वभावतः इच्छा अस्ति तादृशः, तर्हि तत्र उ भवति। तर्हि मिलित्वा आशंसु, आशंसु इति भवति। तस्मात् सुप्रत्ययः तस्य तस्य ऋत्वे पुनः विसर्गे, तर्हि किं भवति? आशंसुः इति भवति। आशंसुः इति भवति। आशंसुः इति भवति। नेक्स्ट भिक्ष शब्दः भिक्षुः। भिक्षुः इति यस्य भिक्षाटनं स्वभावः अस्ति, यस्य भिक्षाटनं स्वभावः अस्ति सः सः भिक्षुः इत्युच्यते। भिक्षाटनं स्वभावः यस्य भवति सः भिक्षुः इत्युच्यते। भिक्षुः तत्रापि एवमस्ति। तत्र किमस्ति? भिक्षुः धातु, भिक्षु धातु। भिक्षायाम् अलाभे लाभे च इति सूत्रम् इति धातु वयं दृष्टवन्तः। भिक्षते भिक्षेते भिक्षन्ते इति पूर्वं। तेन कारणेन नवीनं नास्ति। भिक्ष इति धातु भवति। तस्मात् उप्रत्ययः भवति।
एवमेव भवति तत्र तत्र किं भवति मिलित्वा किं भवति भिक्षुः भिक्षु इति भवति तस्मात् सुप्रत्ययः सुप्रत्ययोत्तरं तस्य पुनः ऋत्वं पुनः तस्य विसर्गः तर्हि किं रूपं भवति भिक्षुः इति रूपं भवति भिक्षुः इति रूपं भवति भिक्षधातोः अनेन सूत्रेण उप्रत्ययः मिलित्वा भिक्षु तत्र प्रथम एकवचने सुप्रत्यये ऋत्वे विसर्गे भिक्षुः इति रूपं भवति भिक्षुः इति रूपम् इति तस्य विवरणमस्ति तदनन्तरं पुनः अग्रे गच्छामः एतत् सूत्रं तावदेव अस्ति एतस्य विवरणं तावदेव अस्ति सना चिकीर्षुः आशंसुः भिक्षुः इति अस्ति विन्दुरिच्छुः इति अग्रिमं सूत्रम् विन्दुरिच्छुः निपातयति अत्र निपातयति वेतेः नुम् इषेः छत्वं च निपात्यते इति अस्ति तत्र विदधातु विदधातोः उप्रत्ययः तेन सह धातोः नुमागमः इषधातु इषधातोः उप्रत्ययः तेन सह धातोः षकारस्य स्थाने छकारादेशः एतयोः निपातनं क्रमशः विन्दु इच्छु इति शब्दद्वयं निपात्यते किं किमस्ति विन्दुः इच्छुः इति शब्दद्वयं निपात्यते विदधातोः नुम् आगमः उप्रत्ययः निपात्य बिन्दुः इति रूपम् इषधातोः छत्वम् उत्वम् उप्रत्ययः च निपात्य किं रूपम् इच्छुः इति रूपम् वेत्ति तच्छीलः बिन्दुः यः जानाति वेत्ति जानना यस्य स्वभावः अस्ति तस्य नाम बिन्दुः इत्युच्यते बिन्दुः इत्युच्यते इच्छति इति इच्छुकः यः यस्य इच्छा अस्ति इच्छुकः इच्छुकः इत्यर्थे इच्छुः इति प्रयोगः शब्दद्वयमपि अत्र निपात्यते शब्दद्वयं निपात्यते तत्र पश्य सूत्रार्थं पश्य विदेः नुमागमः इषेः छत्वमुकारश्च प्रत्ययः उकार प्रत्ययः च निपात्यते तच्छीलादिषु कर्तृषु अर्थेषु वेदनशीलः बिन्दुः एषणशीलः इच्छुः इति अस्ति एषणशीलः इत्युक्ते यस्य इच्छा इच्छुकः इत्यर्थे वेदनशीलः इत्युक्ते यः जानाति सः सिद्धान्तकौमुद्यां वेत्तेः नुम् एषेः छत्वं च निपात्यते वेत्ति तच्छीलः विन्दः इच्छति इति इच्छुः इति उदाहरणद्वयं तत्र एवं दत्तमस्ति निपातितमस्ति निपातनमस्ति इति कृत्वा अधिकतया प्रक्रिया अपि न द्रष्टव्या अस्ति तत्र विदधातु विदज्ञाने इति धातु वयं जानीमः इतः पूर्वं बहुवारं दृष्टधातुः अस्ति विदज्ञाने विदज्ञाने इति धातु तस्मात् उप्रत्ययः निपात्यते पुनः किं निपात्यते नुमागमः च निपात्यते नुमागमः निपात्यते चेत् तत्र किं भवति नुम मध्ये आगच्छति वि न नुमागमः नुमागमः एवं भवति अनन्तरम् उ एतदपि निपातितं मिलित्वा किं भवति विन्दु इति भवति तस्मात् सुप्रत्ययः अभवत् खलु सुप्रत्ययस्य ऋत्वे विसर्गे किं रूपं बिन्दुः इति रैट् तर्हि अत्र निपातनद्वयं किं किम् अस्ति उप्रत्ययः अपि निपात्यते नुमागमः च निपात्यते अग्रिमधातु इषु इच्छाया इषु इच्छाया
इषु इच्छायाम् इति धातु इच्छति इष इच्छायाम् इति धातु अत्र किं भवति अत्र इष धातोः इष इति धातुः अस्ति न इष् इत्यवशिष्यते इष उप्रत्ययः विधीयते तदनन्तरं किं करोति तत्र षकारस्य स्थाने छकारः आदेशः भवति तत्र षकारस्य स्थाने किं भवति छकारादेशः भवति राइट तर्हि कथं भवति इ एवं भवति इच्छ इति भवति खलु इच्छ इति भवति तत्र किं भवति पुनः तत्र तुकागमः भवति छेच छेज इति सूत्रेण तत्र तुकागमः भवति तुकागमः भवति चेत् इ त छ च अनन्तरम् उ भवति अनन्तरं तकारस्य श्चोश्चुनाश्चुः इति सूत्रेण चुत्वं भवति चेत् इ च किम् अभवत् इच्छुः इति सिद्धम् अभवत् न इच्छ अनन्तरम् उ मिलित्वा किं भवति इच्छुः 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 इति भवति सुप्रत्यये ऋत्वविसर्गे इच्छुः इति रूपं भवति इति तत्र रैट् बिन्दुः इच्छुः इति तत्र बिन्दुरिच्छुः इति तावदेव अग्रिमं सूत्रं क्या छन्दसि इति अग्रिमं सूत्रं क्या छन्दसि छन्दसि क्या देवाञ्जिगादि सुम्नयुः इति दत्तमस्ति तत्र क्या छन्दसि इति उप्रत्ययविधायकं सूत्रम् क्यच् प्रत्ययान्त धातु तदेव क्या छन्दसि इति अस्ति क्यात् क्यात् इति एकं पदं छन्दसि इति अपरं पदं क्या छन्दसि तत्र एवमस्ति एतत् क्या छन्दसि क्यात् छन्दसि इति द्विपदं सूत्रं क्यात् छन्दसि इति द्विपदं सूत्रम् क्या इति केषां ग्रहणं भवति इति उक्तं तत्र क्यच् प्रत्ययान्त शब्द क्यच् क्यङ् क्यश् एतेषां ग्रहणं प्रत्ययत्रयस्य ग्रहणं भवति क्या इत्यनेन क्यात् इत्युक्ते क्यच् प्रत्ययान्त शब्दः क्यङ् प्रत्ययान्त शब्दः क्यश् प्रत्ययान्त शब्दः एतेभ्यः तदेव क्यप् प्रत्ययान्तात् धातोः छन्दसि विषये वेद विषये तच्छीलादिषु कर्तृषु उकार प्रत्ययः भवति इति अस्ति यदा सुप आत्मनः क्यच् इत्यादि सूत्राणि सन्ति तत्र क्यच् प्रत्यय विधायक सूत्राणि सुप आत्मनः क्यच् इत्यादि वयम् इतः पूर्वं दृष्टवन्तः एतत् सर्वं एतत् पश्यतु एतत् क्यच् प्रत्ययान्त सूत्रमस्ति तत्र पश्यतु वयं पठितवन्तः इतः पूर्वम् एतत् सर्वम् आगतमस्ति 3.1 मध्ये यदा पुत्रमिच्छति इति तादृशार्थे आत्मनः क्यच् इति पुत्रीयते इत्यादि उदाहरणानि पूर्वं पठितवन्तः अस्तु नाम तत्र एवमस्ति
वैदिकविषयः एषः क्यच् प्रत्ययान्तधातुभ्यः किं भवति तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु कर्तृषु अर्थेषु उप्रत्ययः भवति इति सूत्रार्थः भवति तस्य सूत्रार्थः स्पष्टः तत्र किं भवति क्या इति क्यच् क्यं क्यशां सामान्येन ग्रहणं क्यप्रत्ययान्तात् धातोः किं भवति छन्दसि विषये तच्छीलादिषु कर्तृषु किं भवति तच्छीलादिषु कर्तृषु उकार प्रत्ययः भवति इति सुम्नयुः इति उदाहरणमस्ति सुम्नयुः इति देवान् जिगाति सुम्नयुः इति यः सुम्नयुः भवति सुम्नयुः इति यः सुम् इत्युक्ते सम् इत्यर्थः सुम्न इत्युक्ते सुखम् यः सुखमिच्छति सः किं करोति देवान् जिगाति देवानां किं करोति गायनं करोति तेषां प्रशंसा वा कीर्तनं वा तत् करोति इत्यर्थः इति तस्य आशयः सः देवान् जगाति सुम्नयुः यः सुखमिच्छति सः देवानां विषये गायनं करोति इत्यर्थः आत्मनः सुम्नमिच्छति इति अस्ति आत्मनः सुम्नम् इच्छति सुखमिच्छति सुम्नमिच्छति इत्युक्ते सुखमिच्छति इत्यर्थे आत्मनः सुम्नम् इच्छति अथवा आत्मनः सुखमिच्छति इत्यर्थे सुम्न शब्दात् किं भवति क्यच् प्रत्ययः भवति तत्र क्यच् प्रत्ययः भवति चेत् तस्यापि किमस्ति क्यच् प्रत्ययः सनादिगणे अन्तर्भवति सनादिगणे अन्तर्भवति इति कृत्वा तस्य किम् अस्ति तस्य धातुसंज्ञा अस्ति तर्हि पश्यतु तत्र किमस्ति सुम्न शब्दः तस्मात् क्यच् प्रत्ययः सुम्न य एकक्षणं कः शब्दः नामरूपमस्ति सुम्न इति नामरूपं सुम्न इति नामरूपमस्ति सुखम् इत्यर्थे तस्मात् किं भवति कः प्रत्ययः सुप आत्मनः क्यच् इति सूत्रेण क्यच् प्रत्ययः क्यच् प्रत्ययः क्यच् प्रत्यय ततः पूर्वम् एक अम् अपि भवति खलु सुम्न अम् सुम्नम् आत्मनः तद्धितरूपं सुम सुम्नम् इति भवति खलु आत्मनः सुम्नम् इच्छति इत्यर्थे तत्र किं भवति परन्तु तस्य लोपः भवति तेन कारणेन तत् सुम्न इत्येव अहं लिखितवान् अस्मि तत्तु सुपः एव खलु प्रत्ययः अम् इति सुप्रत्ययः एव खलु अम् इति आत्मनः किमिच्छति सुखमिच्छति सुम्नम् इच्छति द्वितीया अप्रत्ययः तस्य तु सुपो धातु प्रातिपदिकः तद् गच्छति तदेव अहं न लिखितवान् इति मम कथनस्य आशयः अं प्रत्ययम् अत्र अहं न दत्तवान् इत्युक्ते तदा ज्ञातव्यं ककारस्य लोपः चकारस्य लोपः तर्हि य इति भवति सुम्न य इति तिष्ठति सुम्न य इति तिष्ठति चेत् तत्र किं भवति एतस्मात् सनाद्यन्तो धातवः इति धातुसंज्ञा भवति सुप् इत्यादिकं लोपः भवति सुम्ना या इति भवति सुम्ना या इति तिष्ठति कारणम् एवं मूलतः एवमस्ति सुम्ना या इति यदा भवति तदा किं भवति अत्र धनाद्यन्तधातवः इति धातुसंज्ञा भवति चेत् सुबो धातु प्रातिपदिकयोः इति अम् इत्यस्य लोपः भवति तर्हि सुम्ना या इति तिष्ठति अग्रे एकं सूत्रमस्ति खलु तत्र दत्तमस्ति आम् अत्र अस्ति कुत्रापि अस्ति खलु अत्र अस्ति किं सूत्रमस्ति न छन्दस्य पुत्रस्य इति सूत्रमस्ति खलु न छन्दस्य तत्र ईत्वं न भवति तत्र किं भवति तत्र क्यचिच इति सूत्रेण
तत्र ईत्वं भवितुम् अर्हति। आम् केति च इति सूत्रेण तत्र ईत्वं भवितुम् अर्हति। तस्य निषेधः तत्र दत्तः अस्ति। न छन्दस्य पुत्रस्य इति तत्र निषेधः भवति। तत्र निषेधः भवति। तेन तस्मादेव सुम्नय इत्येव रूपं भवति। सुम्नय इत्येव रूपं भवति। सुम्नय इत्यस्मात् पुनः किं भवति? क्या छन्दसि इति सूत्रेण प्रत्ययः भवति। सुम्नय इति भवति, उप्रत्ययः भवति। एवं सुम्नय उ, सुम्नय उ इति स्थिते तत्र अतोलोपः इति सूत्रेण यकारोत्तर अकारस्य लोपः भवति। यकारोत्तर अकारस्य लोपे किं भवति? एवं भवति, सुम्नयु इति भवति। सुप्रत्यये ऋत्वे विसर्गे सुम्नयुः इति रूपं भवति। तो सुम्नयुः इत्युक्ते किं भवति? यः सुखम् इच्छति इति अर्थः। सुम्नयुः इति, सुम्नयुः इत्युक्ते सुम्नयुः, सुम्नयु, सुम्नयवः इति तत्र यः सुखम् इच्छति इत्यर्थे सः देवानां कीर्तनं करोति, पूजनं करोति इत्यर्थः। इति एकः विषयः समाप्तः। अग्रिमं सूत्रम् आदृगमहन जन किकिनौ लिट्च इति सूत्रम्। आदृगमहन जनः किकिनौ लिट्च इति कि अनन्तरं किन्। आदृगमहन जनः किकिनौ लिट्च प्रत्ययद्वयं विधीयते। किं किं? कि इति प्रत्ययः, किन् इति प्रत्ययः। तत्र आदृ, आदन्तात् ऋदन्तात् गमादिभ्यश्च इति। आदृ इत्युक्ते आकारान्तधातुभ्यः इत्यर्थः। तच्छील, तद्धर्म, तत्साधुकार्येषु अर्थेषु आकारान्तधातुभ्यः। आत् ऋकारान्तधातुभ्यः। तद्विहाय पुनः किं किम् अस्ति? तत्र गम हन जन एतेभ्यः आकारान्तेभ्यः, ऋवर्णान्तेभ्यः, गम हन जन इत्येतेभ्यश्च छन्दसि विषये तच्छीलादिषु किकिनौ प्रत्ययौ भवतः इति। किकिनौ प्रत्ययौ कि इति प्रत्ययः भवति, अथवा उभयत्रापि किमस्ति? उभयत्रापि ककारः इत्संज्ञकः, किन् इत्यत्र नकारः अपि इत्संज्ञकः, केवलम् इकारमात्रम् अवशिष्यते। निकरणं स्वरार्थमस्ति तत्र। कि तु भवन्तः जानन्ति, कि इति च इति तस्य निषेधः। तर्हि अन्ततो गत्वा अवशिष्येत अनुबन्धलोपे इ इति अवशिष्येत। कि इत्यत्रापि इकारः अवशिष्येत, लुप्येत, लोपानन्तरम् अनुबन्धलोपानन्तरम्। अनन्तरं किन् इत्यत्रापि अनुबन्धलोपानन्तरं तत्र इकारः अवशिष्येत। ककारस्यापि लोपः भवति, नकारस्यापि लोपः। तर्हि केभ्यः धातुभ्यः कि किनौ भवतः? आकारान्तेभ्यः धातुभ्यः, ऋकारान्तेभ्यः धातुभ्यः, गम हन जन एतेभ्यः धातुभ्यः च कस्मिन् अर्थे? तच्छील, तद्धर्म, तत्साधुकार्येषु कर्तृषु किं भवति? किकिनौ प्रत्ययौ भवतः इति अस्ति। किकिनौ प्रत्ययः भवति कस्मिन्? वेदे, वेदविषये। तस्य लिड्वद् भावः अपि अस्ति। लिट् च, लिट्टिव तस्य भवति, लिड्वद् भावः भवति, अतिदेशः क्रियते। तर्हि आदन्तात् ऋदन्तात् गमादिभ्यश्च किकिनौ स्तः छन्दसि तौ च लिट्वत्। एतयोः प्रत्ययोः वैशिष्ट्यं नाम एतौ द्वौ प्रत्ययौ अपि कथमिव भवति? लिट्टिव भवति, लिड्वत् स्यात्। अतिदेशसूत्रमस्ति, लिड्वत् स्यात् इति अस्ति। तर्हि तद् आधारेण रूपाणि द्रष्टव्यानि भवन्ति।
आकारान्त धातु ऋकारान्त धातु गम हन जन एतेभ्यः धातुभ्यः काशिकायां तावदेव अस्ति। तत्र एतदेव सिद्धान्तकौमुद्याम् आदन्तात् ऋदन्तात् तत्र गमादिभ्यश्च किकिनौ स्तः तौ च लिड्वत् पपिः सोमं गदिर्गाः बभ्रिर्वज्रं जग्मियुर्वा जग्निर्वृत्रममित्रियं जज्ञिः इत्यादि उदाहरणानि तत्र सन्ति। वैदिकप्रयोगाः एते सर्वे वैदिकप्रयोगाः, तेन तस्य भिन्नप्रयोगः भवति। तथापि वयं रूपाणि पश्यामः। प्रथमम् उदाहरणमस्ति पपिः सोमं। यः सोमरसं पीतवान् पिबति, तस्य स्वभावः अस्ति तादृशः पपिः इत्युच्यते। पपिः इत्युक्ते सोमरसपानम् अस्ति। पाधातोः अनेन सूत्रेण कः प्रत्ययः भवति, अन्यथा कः प्रत्ययः भवति, प्रत्ययः भवति। पाधातोः कि प्रत्ययः भवति अथवा किन् प्रत्ययः भवति। तर्हि किं भवति, तत्र अनुबन्धलोपे पा इति भवति, पा इ इति भवति। पा इति भवति एतस्य किं भवति, लिट्लकारः, लिट्लकार इव द्रष्टव्यं भवति, लिड्वद्भावः भवति। लिड्वद्भावः भवति चेत् किं भवति, लिडिधातोरनभ्यासस्य इति सर्वं भवति खलु। तर्हि पा शीघ्रं शीघ्रं वदतु, पा इति भवति। अनन्तरम् अनुबन्धलोपे इति भवति। तर्हि अग्रे इति भवति। आतोलोप इटि च, आतोलोप इटि च इति सूत्रेण अकारस्य लोपः भवति, आकारस्य लोपः। तर्हि किं भवति, प इ इति भवति। आतोलोप इटि च इति सूत्रेण आकारलोपः। तर्हि मिलित्वा पप्पि इति भवति। सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे पप्पि पपिः इति रूपं भवति। पपिः इति रूपं। पपिः सोमम् इति अस्ति। दधिः गाः इति अग्रिमम् उदाहरणं। दधिः गाः दा धातोः उदाहरणमस्ति। दधिः गाः इति अत्र, अर्थात् गाय गां ददाति तादृशस्वभाववान् इत्यर्थः। गां ददाति इति तादृशस्वभाववान् अस्ति सः। तत्र कः धातुः अस्ति, डुदान्य, डुदान्य इति अस्ति। तर्हि एवमेव समानमेव भवति। दा अनन्तरम् इ भवति, लिट्वद् भवति। तर्हि दा दा इ भवति। हलादिशेषे दा दा इ भवति। तदनन्तरम् आतोलोप इटि च इति सूत्रेण तत्र किं भवति, द इति भवति। तदनन्तरम् इ भवति। तदनन्तरं मिलित्वा किं भवति, ददि इति सिद्धम्।
भवति सुप्रत्ययरुत्ते विसर्गे सुप्रत्ययरुत्ते विसर्गे किं भवति दधिः इति दधिः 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 इति दधिः अग्रिमम् उदाहरणं बभिः अभ्रिः वज्रम् तत्र ऋकारान्तधातु दुभ्रञ्य धारणपोषणयोः इति ऋकारान्तधातु भृ यः वज्रं धरति वज्रायुधम् इन्द्रः इत्यर्थः यः वज्रायुधस्य धारणं करोति सः वज्रायुधस्य धारणं करोति सः तर्हि बभ्रिः इति प्रयोगः बभ्रिः बभ्रिः इति कथं भवति तर्हि भृ धातु प्रक्रिया भृ इ अग्रे दित्वं भृ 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 इ इ तर्हि अग्रे अत्र किं भवति पुनः उरत् उरत् इति सूत्रं स्मरन्ति उरत् उरत् इति भवति चेत् किं भवति भर् भर् भृ इ हलादिशेषः भ भृ इ भृ इ अभ्यासे चर्चा अभ्यासे चर्चा अभ्यासभगानस्य जस्त्वं जस्त्वं ब भृ इ भ ब भृ इ इ इति भवति यणादेशः भृ इ इति ब भृ इ इति भवति तत्र ऋकारस्य गुणः भवति ऋकारस्य गुणः भवति चेत् किं भवति यण् यण् भवति यणादेशः क्षम्यतां यणादेशः भवति तर्हि बभ्रि भवति ऋकारस्य यणादेशे बभ्रि ऋकारस्य यणादेशे इको यणचि यणादेशे बभ्रि इति भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य विसर्गे बभ्रिः बभ्रिः इति बभ्रिः जग्मिः युवा इति अस्ति अग्रिमं जग्मिः युवा जग्मिः इति तत्र अनुधातोः उदाहरणं गमधातोः उदाहरणमस्ति जग्मिः चलना चलना यस्य स्वभावः अस्ति यः गच्छति सः स्वभाववान् इति तत्र कः धातुः अस्ति गमधातु गम्लधातु गमधातु गमधातोः कि अथवा किन् पुनः किं भवति गम गम इ द्वित्वं गम गम अनन्तरं तत्र ग गम इ कुहोष्टुः ज गम इ तत्र ज अनन्तरं ग म अनन्तरं इ मिलित्वा न तत्र पुनः किं भवति गमहन तदेवं भवति खलु किं भवति जनगणखसाम् इति उपधालोपः भवति उपधालोपः भवति गकारोत्तर अकारस्य लोपः भवति ज ग म इ राइट मिलित्वा जग्मि इति भवति सुप्रत्ययः सुप्रत्ययस्य ऋत्वे विसर्गे जग्मिः इति भवति जग्मिः इति भवति इतोपि उदाहरणानि सन्ति तेन उदाहरणेन सह वयं श्वः पश्यामः अद्य वयम् अत्र तिष्ठामः अत्र अलं कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शान्ति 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 धन्यवादः।